ായണീയൻ ദശകം നാൽപ്പത്തി ആറ് കൃഷ്ണന്റെ വായിൽ യശോദ ലോകം മുഴുവൻ കണ്ട കഥ സ്വയമുത്താനശയേ സ്തനന്ദയേ परिजृम्बणदो व्यपावृते वदने विश्वमचष्टवल्लवी पुनरप्यदबालकै समम् त्वयि लीलानिरदे जगत्पदे फलसञ्जय वञ्चन क्रुधा तव मृद्वोचनम् ऊचुरर्बकाः अयिते प्रलयावदौ विभो चिदितो यादिसमस्तभक्षिणः मृदुपाशनदोरुचा भवेद् इति भीता जननी चु कोपसा ऐ दुर्विनयात्मक किमु मृत्सा भक्षिता इति मातृगिरम् चिरम् विभो विददाम् त्वम् प्रदिजग्निषे यिते सकलैर्विनिश्चिदे विमदिच्छेद्वदनम् वितार्यताम् इति मादृविभल्सितो मुखम् विकसत्पद्मनिबम् व्यतारय अपि मृल्लवदर्शनोत्सुकाम् जननी ताम् बहु तर्पयन्निव पृथिवीम् निखिलाम् न केवलम् भुवनान्यप्यखिलान्यदीदृशः कुहचिद्वनमम्बुदि क्वचित् क्वचिदब्रम् कुहचिद्रसातलम् मनुजादनुजा क्वचित् सुराः ददृशे किम् न तदा त्वदानने कलशाम्बुदिशायिनम् पुनः परवैगुण्डपदादिवासिनम् सुबुरच्च निजार्बकात्मकम् कदिदा त्वाम् न ददश्च सा मुखे विकसद् भुवने मुहोदरे ननुभूयोऽपि तदा अनया भवान् अनवस्ताम् जगदाम् ददा तनोद् तदा क्षणम् जननीताम् प्रणयेन मोहयन् स्तनमम्ब दिशेत्युपासजन् भगवन् अल्बुद बाल माम् सर्वत्र गोविन्द नाम सङ्कीर्तनम् गोविन्दा गोविन्द नारायणा अखिल गुरो भगवन् नमस्ते हरे कृष्णा ായിരപ്പ നാരായണ നാരായണ നാരായണ